ते द्वितीवंद भन्ते द्वारत न कत्थम सभापरादम खम तो मे भन्ते तृतीय पी बंदा मे भन्दे न कत्थम सभापरादम खम तो मे भन्ते ओका अहं ती भंते तीस नदी सदी धम्माचा अहम कथ बा शीलंग दैत मे भन्दे यम वह तंगदे अहम भन्दे नमोत भगवत अर्हत समुदस् नमो तस्य भगवतो अर्तु समासम्बुदस्य बुद्धं शरणं गच्छामि बुद्धं शरणं गच्छामि भ्रमं शरणं गच्छामि भ्रमं शरणं गच्छ गच्छामि सङ्घं शरणं गच्छामि द्वितीयंपि बुद्धं शरणं गच्छामि तृतीयं वि बुद्धं शरणं गच्छामि द्वितीयंपि धम्मं शरणं गच्छामि तृतीयंपि धम्मं शरणं सङ्घं शरणं गच्छामि द्वितीयंपि सङ्घं शरणं गच्छामि द्वितीयंपि बुद्धं शरणं गच्छामि तृतीयंपि बुद्धं तृतीयमपि सङ्गणशरणं गच्छामि तृतीयमपि संस्ग शरणं गच्छामि ते अहं मि सुरामिरय मद्यपमादथाना विरमणि शिखापदं समाधयामि तिसरणेन सतिं पञ्चशीलं धर्मं साधुकं सुरचितं ग्वा अपमादेन शीलां सम्पा सपदा सकल विदुरयानम दिव सुजीव निमलचतू विरुषण गौरवर्णन सुखा अभयचि दिवय काम रत्नतु साधु वर दानतु आद्य कुलभूषण तु भीमराजा सकल विद्यापति ज्ञानसत् संहति शास्त्रशासनमती भूदितेजा पङ्गजन उदार भगवन् पथ को नीर्ण स्मृति धारिता उधारि गया का मार्ग साजन रास्त घटना कृति ahamam nam sangha